ॐ नमः शिवाय श्रीगुरुदक्षिणामूर्तिस्तोत्रम् ॐ यो ब्रह्माणं विददाति पूर्वं यो वै वेदास्य प्रहिनोति तस्मै तं ह देहमात्मबुद्धिप्रकाशम् मुमुक्षुर्वै, शरणमहं प्रपद्ये ॐ मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वर्षिष्टान्ते वसतृषिगणैरावृतं ब्रह्मनिष्ठैः चार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिं स्वात्मरामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातारमा भुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्चेदक्षिं नमामि चित्रं वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानम् स्यास्तु छिन्नसंशयाः नितये सर्वविद्यानां विषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः चित्कनाय महिषाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिनी व्योमव्याप्तदेहाय दक्षिणामूर्तये नमः अङ्गुष्टतर्जनी योगमुद्रा व्याजेन योगिनां श्रोत्यर्थम् ैक्यं दर्शयन्यो गता शिवः ॐ शान्ति शान्ति शान्तिः विश्वं दर्पणदृश्यमाननगरी तुय्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यदा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदितं प्राग्निर्विकल्पं पुना माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्बयत्यपि वै महायोगी वयस्वेच्छयां तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात्तत्त्वमसीतिवेदवचसा यो बोधयत्याश्रितान् यस्साक्षात्करणाद्भवी न पुनरुद्धिर्भवाम्बोनिदौ तस्मै श्रीगुरुमूर्तये न म श्रीदक्षिणामूर्तये नानाचित्तघटोद्धरस्थितमः दीपबाभास्वरं ज्ञानं यश्यतु चक्षुरादिकरणद्वारा बहिःस्पन्दते जानामीति तमेव बान्धमनुभाग्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदु स्त्रीबालान्दजडोपमा स्वहमिति भ्रान्ता वृषंवादिनां मायाशक्ति विलासकल्पितमः व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये राहुग्रस्त तदिवाकरीन्दुसदृशो माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सु सुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये ्यादिष्वपि जाग्रदादिसु तदा सर्वास्वस्थास्वपी व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रयाम् तस्मै श्रीगुरुमूर्तये न मैतं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतां शिष्यचार्यतया तदैव पितृपुत्राद्यात्मना भेदता स्वप्ने जाग्रतिवाय ईश पुरुषो माया परिभ्रामितां तस्मै श्रीगुरुमूर्तये न म श्रीदक्षिणामूर्तये गूरम् निलोम्बरमार्नादो हिमांशु पुमान् भाति त्याभातिचराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये न मैदं श्रीदक्षिणां मूर्तये सर्वात्मत्वमिति स्तुटीकृतमिदम् यस्मादमुस्मिंस्तः तेनाश्वश्रवणात्तदर्थमननाध्यानास्य सङ्कीर्तनात् संकीर्तनात् शादीश्वरत्वं स्वतः सिद्धे तत् पुनरष्टदा परिणतं च ऐश्वर्यमव्याहतम् इति श्रीमच्छङ्कराचार्यविरचितम् श्रीदक्षिणामूर्तिस्तोत्रं सम्पूर्णम्